अथ चतुर्थोऽध्यायः। सूत उवाच अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिमलौकिकीं निजलोकं परित्यज्य भगवान् भक्तवत्सलः वनमाली घनश्यामः पीतवासः मनोहरः काञ्चीकलापरुचिरो लसन्मुकुटकुण्डलः त्रिभङ्गललितस्सारो कौस्तुभेन विराजितः कोटिमन्मथलावण्यो हरिचन्दनचर्चितः परमानन्दचिन्मूर्ति मधुरो मुरलीधरः आविवेश स्वभक्तानां हृदयान्यमलानि च वैकुण्ठवासिनो ये च वैष्णवा उद्धवादयः तत्कथा श्रवणार्थं ते गूढरूपेण संस्थिताः तदा जयारावो रसपुष्टिरलौकिकी सूर्णप्रसूनवृष्टिश्च मुहुशङ्करवोऽप्यभूत् तत्सभा संस्थितानां च देहगेहात्मविस्मृतिः दृष्ट्वा च तन्मयावस्थां नारदो वाक्यमब्रवीत् अलौकिकोऽयं महिमा मुनीश्वराः सप्ताहजन्योऽद्य विलोकितो मया मूढशठाये पशुपक्षिणोऽत्र सर्वेऽपि निष्पापतमा भवन्ति अतो नैलोकेन नु नास्ति किञ्चित् चित्तस्य शोधाय कलो पवित्रम् अगौघविध्वंसकरं तथैव कथा समानं भुवि नास्ति चान्यत् के विशोध्यन्ति वदन्तु मह्यं सप्ताहयज्ञेन कथामयेन कृपालुभिर्लोकहितं विचार्य प्रकाशितः कोऽपि नवीनमार्गः कुमार ऊचुः ये मानवः पापकृतस्तु सर्वदा सदा दुराचाररता विमार्गगाः क्रोधाग्निदग्धा कुटिलास्सकामिनः सप्ताहयज्ञेन कलो पुनन्ति ते सत्येन हीनः पितृमातृदूषकास् कृष्णाकुलाश्रमधर्मवर्जिताः एदम्भिकमत्सरिणोऽपि हिंसकाः सप्ताहयज्ञेन कलो पुनन्ति ते पञ्चग्रपापस्थलसद्मकारिणः क्रूरा पिशाचा इव निर्दयाशये ब्रह्मा स्वपुष्टा व्यभिचारकारिणः सप्ताहयज्ञेन कलो पुनन्ति ते कायेन वाचा मनसापि पातकं नित्यं प्रकुर्वन्ति शठाठेन ये परस्वपुष्टा मलिना दुराशया सप्ताहयज्ञेन कलो पुनन्ति ते अत्र ते कीर्तयिष्याम इतिहासं पुरातनं यस्य श्रवणमात्रेण पापहानिः प्रजायते तुङ्गभद्रातटे पूर्वमभूत्पत्तनमुत्तमं यत्र वर्णः स्वधर्मेण सत्यसत्कर्म तत्पराः आत्मदेवः पुरे तस्मिन् सर्ववेदविशारदः श्रौतस्मार्तेषु निष्णातो द्वितीय इव भास्करः भिक्षुको वित्तवान् लोके तत्प्रिया धुन्धुली स्मृता स्ववाक्यस्थापिका नित्यं सुंदरी सुकुलोद्भवा लोकवार्तारता क्रूरा
प्रायसो बहुजल्पिका शूरा च गृहकृत्येषु कृपणा कलह प्रिया एवं निवसतो प्रेम्णा दम्पत्यो रममाणयोः अर्थः कामास्तयोरासन् न सुखाय गृहादिकं पश्चाद्धर्मः समारब्धास्ताभ्यां सन्तानहेतवे गोभूहिरण्यवासांसि दिनेभ्यो यत्सतः सदा धनार्थं धर्ममार्गेण ताभ्यां नीतं तथापि च न पुत्रो नापि वा पुत्री ततश्चिन्तातुरो भृशम् एकदा स द्विजो दुःखात् गृहं त्यक्त्वा वनं गतः मध्याह्ने तृषितो जातस्तडागं समुपेयिवान् पीत्वा जलं निषण्णस्तु प्रजादुःखेन कर्षितः मुहूर्तादपि तत्रैव सन्न्यासी कश्चिदागतः दृष्ट्वा पीतजलं तं तु विप्रो यातस्तदन्तिकं नत्वा च पादयोस्तस्य निःश्वसन् संस्थितः पुरः यतिरुवाच कथं रोदिषि विप्रत्वं का ते चिन्तावलीयसे वद त्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणम् ब्राह्मण उवाच किं ब्रवीमि ऋषे दुःखं पूर्वपापेन सञ्चितं मदीया पूर्वजास्तोऽयं कवोष्णामुपभुञ्जते मद्दत्तं नैव गृह्णन्ति प्रीत्या देवादिजातयः प्रजादुःखेन शून्योऽहं प्राणां त्यक्तुमिहागतः दिग्जीवितं प्रजाहीनं दिग्गृहं च प्रजां विना दिग्धनं चानपत्यस्य दिक्कुलं सन्ततिं विना पाल्यते या मया धेनुः सा वन्ध्या सर्वथा भवेत् यो मया रोपितो वृक्षः सोऽपि बन्ध्यत्वमाश्रयेत् यत्फलं मद्गृहायातं तच्च शीघ्रं विनश्यति निर्भाग्यस्य नपत्यस्य किमतो जीवितेन मे इत्युक्त्वा स रुरोधोच्चैस्तत्पार्श्वं दुःखपीडितः तदा तस्य यतेश्चित्ते करुणाभुद्गरीयसी तदभालाक्षरमालां च वाचयामास योगवान् सर्वं ज्ञात्वा यतिः पश्चात् विप्रमुचे सविस्तरं यतिरुवाच मुञ्च ज्ञानं प्रजारूपं बलिष्ठा कर्मणो गतिः विवेकं तु समासाद्य त्यज संसारवासनां शृणु विप्र मया तेद्य प्रारब्धं तु विलोकितं सप्तजन्मावधि तव पुत्रो नैव च सन्ततेः सगरो दुःखमवापाङ्गः पुरा तथा रेमुञ्चाद्य कुटुम्बासां सन्न्यासे सर्वथा सुखं ब्राह्मण उवाच विवेकेन भवेत् किं मे पुत्रं देहे बलादपि नो चेत् त्यजाम्यहं प्राणांस् त्वदग्रे शोकमूर्छितः पुत्रादिसुखहीनोऽयं सन्न्यासः शुष्क एव हि गृहस्थः सरसो लोके पुत्रपौत्रसमन्वितः इति विप्राग्रहं दृष्ट्वा प्राव्रवीत् स तपोधनः चित्रकेतुर्गतः कष्टं विधिलेखविमार्जनात् न यस्यास्ति सुखं पुत्रा यथा दैव हतोद्यमः अतो हठेन युक्तोऽसि ह्यर्थिनं किं वदाम्यहं तस्याग्रहं समालोक्य फलमेकं स दत्तवान् इदं भक्षय पत्न्या त्वं ततः पुत्रो भविष्यति सत्यं शौचं दयादान मेकभक्तं तु भोजनं वर्षावधि स्त्रिया कार्यं तेन पुत्रोऽति निर्मलः एवमुक्त्वा ययो योगी विप्रस्थो गृहमागतः पत्न्या पाणौ फलं दत्त्वा स्वयं यातस्तु कुत्रचित्
तरुणी कुटिला तस्य सख्यग्रे च रुरोधः अहो चिन्ता ममोत्पन्ना फलं चाहं न भक्षये फलभक्षेण गर्भः स्यात् गर्भेणोदरवृद्धिता स्वल्पभक्ष्यं ततो शक्तिर्गृहकार्यं कथं भवेत् दैवाद्घाटे व्रजतग्रामे पलायद्गर्भिणी कथं सुखवन्निवस्यद् गर्भस्तं कुक्षेः कथमुत्सृजेत् तिर्यक्चेदागतो गर्भस्तदा मे मरणं भवेत् प्रसूतौ दारुणं दुःखं सुकुमारी कथं सहे मन्दायां मयि सर्वस्वं न नान्धा संहरेत्तदा सत्यशौचादिनियमो दुराराध्यः सदृश्यते लालने पालने दुःखं प्रसूतायाश्च वर्तते बन्ध्या वा विधवा नारी सुखिनी चेति मे मतिः एवं कुतर्कयोगेन तत्फलं नैव भक्षितं पत्न्या पृष्टं फलं भुक्तं चेति तयेरितम् एकदा भगिनी तस्यास्तद्गृहं स्वेच्छया गता तदग्रे कथितं सर्वं चिन्तेयं महतीः मे दुर्बला तेन दुःखेन यनुजे करवाणि किं सा ब्रवीन्मम गर्भोऽस्ति तं दास्यामि प्रसूतितः तावत् कालं स गर्भेव गुप्ता तिष्ठा गृहे सुखं वित्तं त्वं मत्पतिर्यच्छ स ते दास्यति बालकम् षड्मासिको मृतो बाल इति लोको वदिष्यति तं बालं पोषयिष्यामि नित्यमागत्य ते गृहे फलमर्पयधिन्वै त्वं परीक्षार्थं तु साम्प्रतं तत्तदाचरितं सर्वं तथैव स्त्रीस्वभावतः अथ कालेन सा नारी प्रसूता बालकं तदा आनीय जनको बालं रहस्ये धुन्धुलिं ददौ तया च कथितं भर्त्रे प्रसूतः सुखमर्भकः लोकस्य सुखमुत्पन्ना मात्मदेव प्रचोदयात् ददौ दानं द्विजातिभ्यो जातकर्म विधाय च गीतवादित्रघोषोऽभूत् तद्वारे मङ्गलं बहु भर्तुरग्रे ब्रवीद्वाक्यं स्तन्यं नास्ति कुचे मम अन्यस्तन्येन निर्दुग्धा कथं पुष्णामि बालकं मत्स्वसुश्च प्रसूताय मृतो बालस्तु वर्तते तामाकार्य गृहे रक्ष सा तेर्भं पोषयिष्यति पतिना तत्कृतं सर्वं पुत्ररक्षणहेतवे पुत्रस्य धुन्धुकारीति नाम मात्रा प्रतिष्ठितं त्रिमासे निर्गते चाथ साधेनो सुसुभिर्भकं सर्वाङ्गसुन्दरं दिव्यं निर्मलं कनकप्रभं दृष्ट्वा प्रसन्नो विप्रस्तो संस्कारान् स्वयमाददे मत्वाश्चर्यं जनः सर्वे तिदृक्षार्थं समागताः भाग्योदयोऽधुना जात आत्मदेवस्य पश्यता जन्मा बालः प्रसूतस्तु देवरूपीति कौतुकं न ज्ञातं तद्रहस्यं तु केनापि विधियो गतः गोकर्णं तं सुतं दृष्ट्वा गोकर्णं नाम साकरोत् कियत्कालेन तौ जातौ तरुणौ तनया बुभौ गोकर्णः पण्डितो ज्ञानी धुन्धुकारी महाखलः स्नानशौचक्रियाहीनो दुर्भक्षी क्रोधवर्धितः दुष्परिग्रहकर्ता च स्वहस्तेन भोजनं चौरः सर्पजनद्वेषे परभेस्माव्रदीपकः लालनायार्वकान् धृत्वा सद्यः कूपे न्यपातयत् हिंस्रकः शस्त्रधारी च दीनान्धानां प्रपीडकः चाण्डालाभिरतो नित्यं पाशहस्तः सुसङ्गतः
तेन वेश्याकुसङ्गेन पितृं वित्तं तु नाशितम् एकदा पितरौ ताड्य पात्राणि स्वयमाहरत् तत्पिता कृपणः प्रोच्चैः धनहीनोरुरोधः बन्ध्यत्वं तु समीचीनं क्व पुत्रो दुःखदायकः क्व तिष्ठामि क्व गच्छामि को मे दुःखं व्यपोहयेत् प्राणां त्यजामि दुःखेन आकष्टं मम संस्थितम् तदानीं तु समागत्य गोकर्णो ज्ञानसंयुतः बोधयामास जनकं वैराग्यं परिदर्शयन् असारः खलु संसारो दुःखरूपी विमोहकः सुतः कस्य धनं कस्य स्नेहवाञ्ज्वलते निशं न चन्द्रस्य सुखं किञ्चिन् न सुखं चक्रवर्तिनः सुखमस्ति विरक्तस्य मुनेरेकान्तजीविनः मुञ्चा ज्ञानं प्रजारूपं मोहतो नरके गतिः निपतिष्यति देहोऽयं सर्वं त्यक्त्वा वनं व्रज तद्वाक्यं तु समाकर्ण्य गन्तु कामः पिता ब्रवीत् किं कर्तव्यं वने तात तत्त्वं वद सविस्तरम् अन्धकूपे स्नेहपाशे बद्धः पङ्गुरहं षडः कर्मणा पतितो नूनं मामुद्धर दयानिधे गोकर्ण उवाच देहे मां सरुधिरे विमतिं त्यज त्वं जायासुतादिषु सदा ममतां विमुञ्च पश्यानिशं जगदिदं क्षणभङ्गनिष्ठम् वैराग्यरागरसिको भव भक्तिनिष्ठः धर्मं भजस्व सततं त्यज लोकधर्मान् सेवस्व साधुपुरुषान् जहि कामतृष्णाम् अन्यस्य दोषगुणचिन्तनमाशु मुक्त्वा सेवा कथारसमहो नितरां पिब त्वम् एवं सुतोक्तिवसतोऽपि गृहं विहाय यातो वनं स्थिरमतिर्गतः षष्टिवर्षः योक्तो हरेरनुदिनं परिचर्ययासौ श्रीकृष्णमापनियतं दशमस्य पाठात्। जय जयति श्री पद्मपुराणे उत्तराखण्डे श्रीमद्भागवत महात्म्ये विप्रमोक्षो नाम चतुर्थोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। श्री कृष्ण गोविंद हरे हे नाथ नारायण वासुदेव। हे नाथ नारायण वासुदेव। हे नाथ नारायण वासुदेव। हे नाथ नारायण वासुदेव। हे लक्ष्मी नारायण वासुदेव। हे लक्ष्मी नारायण वासुदेव।